श्रीकान्ताय श्रीधराय ओम श्रीकृष्णाय नरसिंहाय नमः। ओम प्राणायाम చేయండి। ओम भूः स्वः ओम नमः ओम जरः ओम तपः ओम सत्यं ओम भूर्भुवस्सुवः देवस्य धीमहि प्रचोदयात्। ओम भोजोतिरसोमृतं ब्रह्म भूर्भुवस्सुवरो। ओम बुद्धित्वया भूदेव नमस्कार చేసుకోండి। बुद्धित्वयालोक भूदेव बुद्धित्वयालोका देवी देवी नमः। अक्षराలు తీసుకొని వాసం చేసుకొని ఎనగాలు వేసుకొని పూర్ణాసనాయ నమః। ఓం సంకల్పం చెప్పండి। మీ కుడి చేయి ఎడమ చేతిలో పెట్టుకుని మీ కుడి తోట विष्णुराज्ञे प्रवर्तमान सत्य ब्रह्मणद्वीपरात्ये श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्री भगवत्भगवताचार्य सन्निधौ अस्मिन् वर्तमानेन चन्द्रमानेन श्री भगवान् संवत्सरे क्रोधिनाम संवत्सरे दक्षिणायने वर्षवद्यां भाद्रपदमासे शुक्लपक्षे सप्तम्यां भौमवासरे अनुराधा नक्षत्रे सुनक्षत्र संयोग समगण्यं निर्विशेषविष्टायां श्रीमान् श्रीमतः गोत्रं जपन्ति। भरद्वाज गोत्रोद्भवस्य राजशेखर नामधेयस्य धर्मपत्नीशः शैलजान्या सपुत्रस्य शिवजोश्री नामधेयस्य शिवकार्तिकेय नामधेयस्य सह कुटुम्बानाम् ओम श्रीमान श्रीमद वशिष्ठ गोत्रोद्भवस्य वेंकटरामकृष्णं राजनामधेयस्य धर्मपत्नीशः सुपुत्रस्य मुद्रोल गोत्रोद्भवस्य शिवनागिरेड्डी नामधेयस्य धर्मपत्नीशः सुपुत्रस्य मुष्टिनोल गोत्रोद्भवस्य सुरेश बाबू नामधेयस्य धर्मपत्नीशः पशुपनेटि गोत्रोद्भवस्य रवीन्द्र नामधेयस्य भरद्वाज गोत्रोद्भवस्य राजशेखर नामधेयस्य सहकुटुम्बानां वार्तिवृत गोत्रोद्भवस्य किरण कुमार नामधेयस्य सहकुटुम्बानां छत्रतिरुमल गोत्रोद्भवस्य प्रसाद नामधेयस्य सहकुटुम्बानां सोमोद्भवमार्चि गोत्रोद्भवस्य रवितेज नामधेयस्य सहकुटुम्बानां माधव गोत्रोद्भवस्य नागराज नामधेयस्य सहकुटुम्बानां वसिष्ठ गोत्रोद्भवस्य कृष्णराज नामधेयस्य सहकुटुम्बानां देवरमाचि गोत्रोद्भवस्य विनय नामधेयस्य सहकुटुम्बानां बहुनूल गोत्रोद्भवस्य प्रवीण नामधेयस्य सहकुटुम्बानां भरद्वाज गोत्रोद्भवस्य वेंकटेश नामधेयस्य सहकुटुम्बानां नरेश नामधेयस्य पैरिपाल गोत्रोद्भवस्य रमेश नामधेयस्य तालूरि गोत्रोद्भवस्य महेन्द्र नामधेयस्य वसुनूल गोत्रोद्भवस्य श्रीकांत नामधेयस्य जलनीटि गोत्रोद्भवस्य श्रीनिवास नामधेयस्य सह कुटुम्बानां చెప్పండి अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फलसिद्ध्यर्थं मानसिक शारीरिक संपूर्ण आरोग्यता फलसिद्ध्यर्थं राजमुखे राजद्वारे सकल कार्येषु दिग्विजय फल सिद्ध्यर्थं आदित्यानि नवग्रह दोष निवारणार्थं मम वृत्ति व्यापार उद्योग दिन दिन अभिवृद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं आध्यात्मिक आदिदैविक आदिभौतिक
పంచమహాపాతక దోష నివారణార్థం గణపతి నవరాత్రి మహోత్సవ శుభకర్మణే చతుర్థ దినోత్సవానాం సాయంకాలే పూజాం కరిష్యే. నీళ్ళు తీసుకుని చేతిలోకి